సౌందర్యలహరిలో 38వ శ్లోకం చదువుకున్నా విన్నా బాలారిష్ట దోషాలు అన్నవి నయమైపోతాయి. చిన్నపిల్లలకు ఎన్నో వ్యాధులు వస్తూ ఉంటాయి కదా. అందుకని శిశువుల అనారోగ్యం పోవాలి అంటే ఈ శ్లోకాన్ని ఖచ్చితంగా చదువుకోవాలి, లేకపోతే స్మరించుకోవాలి. అద్భుతమైన ఆభరణాలు, కొత్త కలెక్షన్ మరియు ఆఫర్లు. సిఎంఆర్ లెగసీ ఆఫ్ జ్యువెలరీ. समुन्मलत्संवित्कमलमकरन्दैतरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव శ్రీమాత, పాలను నీటిని వేరు చేయగల శక్తి కేవలం హంసకే ఉంది. ఎంతో పవిత్రమైన మానస సరోవరం హంసకు నివాసం. పార్వతీ పరమేశ్వరులు హంసేశ్వరి, హంసేశ్వరిని రూపంలో యోగుల మానసమనే సరోవరంలో విహరిస్తూ ఉంటారు. వారు తమ భక్తుల యొక్క దోషములను వదిలివేసి గుణములను మాత్రమే స్వీకరించి భక్తులను అనుగ్రహిస్తారు. జగజ్జనని వికసిస్తున్న జ్ఞానము అనే అనాహత పద్మమందలి మధువును ఆస్వాదించుట యందు ఆసక్తి గలది. యోగీశ్వరుల మనస్సు అనబడే మానస సరోవరమందు సంచరించేది. ఇటువంటిది అని చెప్పడానికి వీలు కానిది 26వ తత్వమైనది అయిన రాజహంస మిథునమును ధ్యానిస్తున్నాము. ఏ హంసల యొక్క పలుకుల వలన వేదాలు 4, వేదాంగాలు 6 మొదలైన 18 విద్యలు జన్మిస్తున్నాయో, ఏ హంసద్వంద్వము నీటి నుండి పాలను వేరు చేసినట్లుగా ద్వేషము నుండి సద్గుణ సముదాయము గ్రహిస్తున్నదో ఆ హంస మిథునాన్ని ధ్యానిస్తున్నాము. సౌందర్యలహరిలోని ఈ శ్లోకం పఠిస్తే ఈ శుభ ఫలితం మనకు లభిస్తుంది. సకల బాలారిష్ట దోషాలు, శిశు వ్యాధులకు నివారణ లభిస్తుంది. పిల్లల వ్యాధులు నయం అవుతాయి మరియు పిల్లలు అనారోగ్యానికి గురవ్వరు. समुन्मलत्संवित्कमलमकरन्दैतरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः
यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम्
भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव समुन्मलत्संवित्कमलमकरन्दैतरसिकम् भजेऽहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव